ఈస్ట్ వెస్ట్ ఆన్ ఛానల్. నా పేరు రణిత. ఇవాళ నేను ప్రథమోధ్యాయం చదువుతున్నాను. భగవద్గీత. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత హఠ ప్రథమోధ్యాయః. అర్జున విషాదయోగః. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. పశ్యేతాం పాండుపుత్రాణాం ఆచార్య మహతీం చమూన్ వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమతా. అత్ర శూరా మహేశ్వాసా భీమార్జున సమాయుధి యుధానో విరాటస్య ద్రుపదస్య మహారథః. దుష్టకేతుశ్చేకితానః కాశరాజశ్చ వీర్యవాన్ పురుజిత్ కుంతిభోజశ్చ शैभ्यश्च नरपुङ्गवः युधामन्यश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः. अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते. भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जयः अश्वत्थामविकर्णस्य सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदद्देतच्च जीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं त्वदमेतेषां बलं भीष्माभिरक्षितम्. अयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. तस्य संजयेन हृष्यं क्रुरुद्धः पितामहः सिंहनादं विनद्योच्चै शङ्खं दद्मौ प्रतापवान्. ततस्वेते हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः. पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः. अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवस्य सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः. दृष्टद्युम्नो विराटश्च सात्विकिश्च पराजितः. द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्. सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत्. नभश्च पृथ्वीं चैव तुमुलो विनुनादयन् अथ व्यवस्थितान् धृत्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्धम्य पाण्डवः. ऋषिकेशं तदा वाक्यम् इदमहामहीपते. अर्जुन उवाच सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् यावदेतान् निरीक्षेऽहं योद्धुकामानास्तितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वेक्षेऽहं ये समागताः. धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः. संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्. भीष्मद्रोणप्रमुखतः सर्वेक्षां च महीक्षिताम्. उवाच पार्थ पश्येत समवेतान् कुरूनिति. तत्रापश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यमातुलान् भ्रातॄन् पुत्रान् पौत्रान् च किंस्तथा ससुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विषीदन्निदमब्रवीत्. अर्जुन उवाच दृष्टद्वेमं स्वजनं कृष्ण युत्सं समुपस्थितं सिदन्ति मम गात्राणि मुखं च परिशिष्यति वेपस्तुश्च शरीरे मे रोमहर्षस्तु जायते गाण्डीवं संस्थिते हस्तात्
त्वक्चैव परिदह्यते न शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव श्रेयानुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामद्ये काङ्क्षितं नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां जित्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहाः मातरः श्वशुरः पौत्राः शालासम्बन्धिनस्तथा एतानुहन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धातराष्ट्रानः का प्रीतिः सज्जनार्दन पापमेवाश्रयेदस्मान् हत्वीतान तदायिनः तस्मान्नरः वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहति चेतसः कुलक्षयं कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयं कृतं दोषं प्रपश्यद्भिर्जनार्दन लक्ष्ये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मो विभवत्युता धर्माभिभुवा कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वास्नेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येष लुप्तबिन्दुदकप्रक्रियाः दोषैरेतैर्कुलज्ञाना वर्णशङ्करकारकैः उत्साद्यायन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति चेदनु शुश्रुम अहो बद महत्पापं कर्तुं व्यवस्था वयं यद्यार्जसुखलोभेन हन्तुं स्वजनमुच्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्रान् नरे हन्युः तन्मे क्षेहतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्गे रतोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः दक्षिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु प्लीज लाइक शेयर and subscribe my Atha's channel.